हरे ओम नमामि दूतं रामस्य सुखदं च सुरद्रमं दीनवृत्त महाबाहुं सर्वशत्रुनिवारणं नानारत्न समायुक्त कुंडलादि विराजितं सर्वदाभीष्टदातारं सतां वै दृढमावहे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्बोदितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैः स्वशक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम् सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासराजविरचितम् यन्त्रोद्धारक हनुमत् स्तोत्रम् सम्पूर्णम्।